श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीलक्ष्मीनृसिंह अष्टोत्तरशतनामस्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलाः उग्रसिंहो महादेवस्तम्भजशोग्रलोचनः। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवस्तम्भजशोग्रलोचनः। रौद्रसर्वाद्भुतश्रीमान् योगानन्दस्त्रिविक्रमः। रौद्रसर्वाद्भुतश्रीमान् योगानन्दस्त्रिविक्रमः। हरिष्कोलाहलचक्री विजयी जयवर्धनः। हरिष्कोलाहलचक्री विजयी जयवर्धनः। पञ्चानना परब्रह्म चाकोरोकोरविक्रमः। पञ्चानना परब्रह्म चाकोरोकोरविक्रमः। ज्वलन्मुखो ज्वलमाली महाज्वालो महाप्रभुः। ज्वलन्मुखो ज्वलमाली महाज्वालो महाप्रभुः। निटिलाशसहस्राक्षो दुर्निरीक्ष्यं प्रतापनः। निटिलाक्षसहस्राक्षो दुर्निरीक्ष्यं प्रतापनः। महातंष्ट्रायुत प्राज्ञचण्डकोऽपि सदाशिवः। निटिलाक्षसहस्राक्षो दुर्निरीक्ष्य प्रतापनः। महादंष्ट्रायुध महादंष्ट्रायुधप्राञ्जश्चण्डकोऽपि सदाशिवः। प्राञ्जश्चण्डकोऽपि सदाशिवः। हिरण्यकक्षपुत्वंसी दैत्यतानवपञ्चनः। हिरण्यकशिपुत्वंसी दैत्यतानवपञ्चनः। गुणभद्रो महाभद्रो फलभद्रसुपत्रकः। गुणभद्रो महाभद्रो फलभद्रसुपद्रकः। कराळो विकारणश्च विशुन्ता सर्वकर्तृकः। शंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरेण विभुः। कराळो विकारणश्च विकर्ता सर्वकर्तृकः। शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः। भैरवाटम्बरो दिव्यः शाश्वतकविमाधवः। अधोक्षजो शरक्षर्वो वरप्रदः। भैरवाटम्बरो दिव्यश्चाश्च्युत कविमाधवः। अधोक्षजो शरक्षर्वो वनमाली वरप्रदः। भैरवाटम्बरो दिव्यशाच्युतकविमाधवः। अधोक्षजो शरक्षर्वो वनमाली वनप्रदः। विश्वम्भरोत्पुतो भव्य श्रीविष्णु। पुरुषोत्तमः। अनकास्त्रानका सत्रश्च सूर्यज्योतिः सुरेश्वरः। विश्वम्भरोद्भुतो भव्यश्री विष्णुः पुरुषोत्तमः। अनकासत्रो नकास्त्रश्च सूर्यज्योतिः सुरेश्वरः। सहस्रबाहुः सर्वज्ञः सर्वविद्धिप्रदायकः। सहस्रबाहुः सर्वविद्यः सर्वसिद्धिप्रदायकः। वज्रदंष्ट्रो वज्रनको महानन्दप्रणित्याः परन्तपः सर्वसिद्धिप्रदायकः। सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः। वज्रदंष्ट्रो वज्रनको महानन्दपरन्तपः। वैष्णतासुकलपूतोत्त उदारकीर्तिपुण्यात्मा महात्मा चण्डविक्रमः चरणागतवत्सलः। वैशाखशुक्लपूतोत्त उदारकीर्तिपुण्यात्मा महात्मा चण्डविक्रमः चरणागतवत्सलः। सर्वमन्त्रैकरूपश्च सर्वयन्त्रवितारणः सर्वतन्त्रात्तं व्यक्तो भक्तवत्सलः सुव्यक्तो भक्तवत्सलः। सर्वमन्त्रैकरूपश्च सर्वयन्त्रवितारणः सर्वतन्त्रार्थं को व्यक्त सुव्यक्तो भक्तवत्सलः। सर्वतन्त्रार्थं को व्यक्तो भक्तवत्सलः। सर्वतन्त्रार्थं को व्यक्त सुव्यक्तो भक्तवत्सलः सुव्यक्तो भक्तवत्सलः। वेदत्रयप्रभुश्च भगवान् परमेश्वरः। श्रीवत्साङ्गश्रीनिवासो जगदव्यापी जगन्मयः। वेदत्रयपूज्यलश्च भगवान् परमेश्वरः। श्रीवत्साङ्गश्रीनिवासो जगदव्यापी जगन्मयः। वैशाखशुक्लपूतोत शरणागतवत्सलः। उदारकीर्तिपुण्यात्मा महात्मा चण्डविक्रमः। जगद्बालो जगन्नाथो महाकायो द्विरूपृतः परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी। जगद्बालो जगन्नाथो महाकायो द्विरूपपृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी। परतत्त्वं परं धाम सच्चिदानन्दविग्रहः। लक्ष्मीनृसिंह सर्वात्मा तीरप्रह्लादपालकः। परतत्त्वं परं धाम सच्चिदानन्दविग्रहः। लक्ष्मीनृसिंह सर्वात्मा तीरप्रह्लादपालकः। इदं श्रीमं लक्ष्मीनृसिंहस्य नाम्नाम अष्टोत्तरं शतं त्रिसन्ध्यं पठेत् भक्त्या सर्वाभीष्टमवाप्नुयात्। इदं श्रीमं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं सहितं। त्रिसन्तयम्य पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात्। इदं श्रीमं लक्ष्मीनृशंस्य नाम्नामष्टोत्तरं शतं त्रिसन्तयम्य पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात्। इति श्रीलक्ष्मी नृसिंह अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। हरिः ओम् तत्सत्।